श्रीविष्णुद्वादशनाम पञ्जरस्तोत्रम्। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्यामरविन्दाभो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः। वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरे। हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः। सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्यामरविन्दाभो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः। वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरे। हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः। सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्यामरविन्दाभो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः। वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरे। हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः। सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्यामरविन्दाभो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां
निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः
एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो
मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो ऋषिकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो ऋषिकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो ऋषिकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो ऋषिकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः
स बाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः। एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः
पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्रे तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः
इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्य दामोदरः स्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। श्रीविष्णु 12 नाम पञ्जरस्तोत्रम् श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।